ओम श्री गणेशाय नमः। श्री संकट नाशन गणेश स्तोत्रम् प्रणमय सिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासम् स्मृणित्य मायुष्कामार्थ सिद्धये प्रथमं वक्रतुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगांक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता। ओम गंगणाधिपते नमः। श्री नारद पुराणे संकटनाशनम् नाम गणेशस्तोत्रम् संपूर्णम्। श्री गणेशाय नमः।